बोले श्री देवाय देव छत्रपति त्रिलोकीनाथ प्रथम तीर्थ कमल नायक श्री आदि प्रभु आदिनाथ भगवान की जय। 1080 पद्मप्रभु भगवान की जय। 1080 24 शंकर भगवान की जय। हे देवाय देव छत्रपति त्रिलोकीनाथ प्रथम तीर्थ कमल नायक श्री आदिनाथ भगवान, आज वैशाख कृष्ण पंचमी गुरुवार के दिन परम पूज्य आचार्य गुरु स्वासी निर्भय सागर जी महाराज के आशीर्वाद से आपको शांति धारा करते हुए विनती करते हैं, प्रभु कि वैश्विक महामारी से सब जी को आगलापन करे, सब जी को सांत्वना करे, सब जी को सुख परिविधान करे। यही भावना के साथ आज की शांति धारा हम सब की ओर से हमारे पुण्यार्जन के लिए बोले देवाय देवी गजानन से आदिनाथ भगवान की जय। देवाय देवी गजानन से 24 तक भगवान की जय। देवाय देवी गजानन से शांतिनाथ भगवान की जय। ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ओम नमो हरते भगवते श्रीमते श्री पार्श्वनाथाय श्री आदिनाथ तीर्थंकराय द्वादश सिद्धाय ध्यान पवित्राय सगुणाय सौम्ये सिद्धाय बुद्धाय परमात्मने प्रमुखाय त्रैलोक्यनाथाय संसार चक्र परिवर्ताय अनंत दर्शनाय अनंत ज्ञानाय अनंत विद्याय अनंत सुखाय सिद्धाय बुद्धाय तलपुरस्कराय सत्य ज्ञानाय सत्य ब्रह्मणे धन्य बड़ा ब्रह्मनिकाय ऋषियादिका सावसायिका प्रमुख चतुर्थ सर्व विनाशनाय घाति कर्म विनाशनाय अघाति कर्म विनाशनाय अपायम अस्माकं चिन्ह अतिकामं चिन्ह अतिकामं चिन्ह क्रोधं चिन्ह अग्निं चिन्ह सर्वशत्रु चिन्ह सर्वोपसर्गं चिन्ह सर्वविघ्नं चिन्ह सर्वभयं चिन्ह स्वराजभयं चिन्ह सचौर्भयं चिन्ह सदुष्भयं चिन्ह समृग्भयं चिन्ह सर्मात्मा चक्रभयं चिन्ह सर्पमन्त्रं चिन्ह ससुर रोगं चिन्ह सर्क्षय रोगं चिन्ह सर्कुष्ठ रोगं चिन्ह सगुण रोगं चिन्ह सर्नरमारिं चिन्ह सर्जरमारिं चिन्ह सर्गजमारिं चिन्ह सर्वश्मारिं चिन्ह सर्गोमारिं चिन्ह सर्वमहिषमारिं चिन्ह स्वधान्यमारिं चिन्ह सर्ववृक्षमारिं चिन्ह सर्वगुलमारिं चिन्ह सर्वपुत्रमारिं चिन्ह सर्वपुष्पमारिं चिन्ह सर्वफलमारिं चिन्ह स्वराष्ट्रमारिं चिन्ह स्वदेशमारिं चिन्ह सर्वेशमारिं चिन्ह सर्विकासाकरी भयं चिन्ह सर्वेत्नीयं चिन्ह सर्वोनीयं चिन्ह सर्वकर्माशकं चिन्ह। ओम सुदर्शन महाराज मम चक्रितं तेजो बल शांति कुरु कुरु भजनानन्तरं कुरु कुरु व्यानन्तरं कुरु कुरु गोकुलानन्तरं कुरु कुरु स्वर्ग्राम नगर केटकर्वत मदन पतन रोनु सभानन्तरं कुरु कुरु लोकानन्तरं कुरु कुरु स्वदेशानन्तरं कुरु कुरु यत्मानानन्तरं कुरु कुरु सर्वं दुःखं अनन्न दद वचच कुटुकुट श्रीगम श्रीगम यशकम लोकेश व्याधि वसन वसदम अवैक्यमार्गं स्वस्ति अस्ति वैश्विक महामारी संकट निवारणार्थ सर्व संकटराय भारत भस्मा जगमुनि मार्ग संविधान चेतन पावन चरमा मन वचन कार्य नमोस्तु नमोस्तु नमोस्तु। कुंता नगरे अतिशय क्षेत्र देवाय देवी गजराज से आदिनाथ दिगंबर मंदिर साक्षात विराजमान परम पूज्य आचार्य गुरु रेखवासी निर्भय सागर जी महाराज के पावन चरण में मन वचन काय सेवा नमोस्तु नमोस्तु नमोस्तु। समस्त मुनि संन्यास समस्त मुनि आचार्य साध्या पुण्यानि परिवार से सकल दिगंबर जैन समाज से शांतिदा देने वाले शांतिदा सुनने वाले शांतिदा करने वाले सकल दिगंबर जैन समाज से सर्वेषां शांतिरस्तु सदास्तु तुष्टिरस्तु सदास्तु पुष्टिरस्तु सदास्तु कांतिरस्तु सदास्तु कल्याणमस्तु सदास्तु सुखमस्तु सदास्तु चित्तमार्गमस्तु सदास्तु दीर्घायुरस्तु सदास्तु विजयोस्तु सदास्तु शक्तिरस्तु सदास्तु भक्तिरस्तु सदास्तु अस्माकं करुणाग्रे समृद्धिरस्तु सदास्तु कुलगोत्र धनं दानं सदास्तु सर्वमास्तुजमलिना ध्वजमानां कुसुतना सितना मुनिसुना देवीनां पास्तादानिना सानिना आयुष्यमित्यं नमः। इष्टनेन मतेनं साध्याय संजोगचारावर्षणम् ओम श्रीमन्तं भगवन्तं कृपाजन्तं विश्वादिमामे पर्यन्तं सचकवृन्देव। अद्य भारते गुजरात प्रांते कलोल्लानगरे अतिशय क्षेत्रे देवाय देवी गजराजस्य मंदिरे मासानुमास मासे वैशाख मासे कृष्णपक्षे पंचमीने गुरुवार सुदिने मुनियालिकानं साक्षाविनानं सकल कर्मक्षयार्थं जलधारा सहित शांतिधारा करवटी स्वाहा। ओम क्लीं शांति कराय स्वाहा। ओम क्लीं शांति कराय शांति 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 स्वाहा। ओम ह्रीं जग शांति कराय शांति नमः। शांति शांति गुरु स्वाहा। सर्वत्र शांति गुरु गुरु स्वाहा। सर्वत्र शांति गुरु गुरु स्वाहा। संभोजिकानां परिपालकानां यतेन सामाजिकबोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञं करोतु शान्तिं भगवान् दिनेन्द्र करोतु शान्तिं भगवान् दिनेन्द्र करोतु शान्तिं भगवान् दिनेन्द्र। बोले देवाय देवी गजराजसी आदिनाथ भगवान की जय। देवाय देवी गजराजसी चौरसिद्धंग भगवान की जय। देवाय देवी गजराजसी शांतिनाथ भगवान की जय। आज के आनंद की जय।